नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्रीछन्दैरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटके नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावस्वत्तरोवतु वासुकिः पातु मां प्राच्ये आग्नेयान्तु धनञ्जयः तक्षको दक्षिणे पातु शैरुत्यां सिंहपालकः महापद्मः प्रतीश्चान्तु वायव्यां सिंहनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोदस्तात् नागभेताळनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः इति नागकवचं सम्पूर्णम्।